श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 95तमः सर्गः। तानि तानि सहस्राणि सारोहाणाञ्च वाजिनां रथानां त्वग्निवर्णानां सध्वजानां सहस्रशः राक्षसानां सहस्राणि गदापरिघयोधिनां काञ्चनध्वजचित्राणां शूराणां कामरूपिणां निहतानि शरैस्तीक्ष्णैः तप्तकाञ्चनभूषणैः रावणेन प्रयुक्तानि रामेणाक्लिष्टकर्मणा। दृष्ट्वा श्रुत्वा च सम्भ्रान्ताः हतशेषा निशाचराः राक्षसीश्च समागम्य दीनाश्चिन्तापरिप्लुताः। विधवा हतपुत्राश्च क्रोशन्त्यो हतबान्धवाः राक्षस्यः सह सङ्गम्य दुःखार्ताः पर्यदेवयन्। कथं शूर्पणखा वृद्धा कराळा निर्नतोदरी आससादवने रामं कन्दर्पमिव रूपिणम्। सुकुमारं महासत्वं सर्वभूतहिते रतं तं दृष्ट्वा लोकनिन्द्या सा हीनरूपा प्रकामिता। कथं सर्वगुणैर्हीना गुणवन्तं महौजसं सुमुखं दुर्मुखी रामं कामयामास राक्षसी। जनस्यास्याल्पभाग्यत्वात् वलिनी श्वेतमूर्धजा अकार्यम् अपहास्यं च सर्वलोकविगर्हितम्। राक्षसानां विनाशाय दूषणस्य खरस्य च चकारा प्रतिरूपा सा राघवस्य प्रदर्शनम्। तन्निमित्तमिदं वैरं रावणेन कृतं महत् वधाय सीता सा नीता दशग्रीवेण रक्षसा। न च सीतां दशग्रीवः प्राप्नोति जनकात्मजां बद्धं बलवता वैरम् अक्षयं राघवेण च। वैदेहीं प्रार्थयानं तं विराधं प्रेक्ष्य राक्षसं हतं येकेन रामेण पर्याप्तं तन्निदर्शनम्। 14 सहस्राणि रक्षसां भीमकर्मणां निहतानि जनस्थाने शरैरग्निशिखोपमैः। खरश्च निहतः संख्ये दूषणस्त्रिशिरास्तथा शरैरादित्यसङ्काशैः पर्याप्तं तन्निदर्शनम्। हतो योजनबाहुश्च कबन्धो रुधिराशनः क्रोधान्नादं नदन् सोऽथ पर्याप्तं तन्निदर्शनम्। जघानबलिनं रामः सहस्रनयनात्मजं वालिनं मेरुसङ्काशं पर्याप्तं तन्निदर्शनम्।
ऋष्यमूके वसन् शैले दीनो भग्नमनोरथः सुग्रीवः स्थापितो राज्ये पर्याप्तं तन्निदर्शनम् धर्मार्थसहितं वाक्यं सर्वेषां रक्षसां हितं युक्तं विभीषणेनोक्तं मोहात् तस्य न रोचते विभीषणवचः कुर्यात् यदि स्म धनदानुजः श्मशानभूता दुःखार्ता नेयं लङ्कापुरी भवेत् कुम्भकर्णं हतं श्रुत्वा राघवेण महाबलम् अतिकायं च दुर्धर्षं लक्ष्मणेन हतं पुनः प्रियं चेन्द्रजितं पुत्रं रावणो नावबुध्यते मम पुत्रो मम भ्राता मम भर्ता रणे हतः इत्येवं श्रूयते शब्दः राक्षसानां कुले कुले रथाश्चाश्वाश्च नागाश्च हताः शतसहस्रशः रणे रामेण शूरेण राक्षसाश्च पदातयः रुद्रो वा यदि वा विष्णुः महेन्द्रो वा शतक्रतुः हन्ति नो रामरूपेण यदि वा स्वयमन्तकः हतप्रवीरा रामेण निराशा जीविते वयम् अपश्यन्तो भयस्यान्तम् अनाथा विलपामहे रामहस्ताद्दशग्रीवः शूरो दत्तमहावरः इदं भयं महाघोरम् उत्पन्नं नावबुध्यते न देवा न च गन्धर्वाः न पिशाचा न राक्षसाः उपसृष्टं परित्रातुं शक्ता रामेण संयुगे उत्पाताश्चापि दृश्यन्ते रावणस्य रणे रणे कथयिष्यन्ति रामेण रावणस्य निबर्हणम् पितामहेन प्रीतेन देवदानवराक्षसैः रावणस्याभयं दत्तं मानुषेभ्यो न याचितम् तदिदं मानुषं मन्ये प्राप्तं निस्संशयं भयं जीवितान्तकरं घोरं रक्षसां रावणस्य च पीड्यमानास्तु बलिना वरदानेन रक्षसा दीप्तैस्तपोभिर्विबुधाः पितामहमपूजयन् देवतानां हितार्थाय महात्मा वै पितामहः उवाच देवताः सर्वाः इदं तुष्टो महद्वचः अद्य प्रभृति लोकां स्त्रीन् सर्वे दानवराक्षसाः भयेन प्रावृता नित्यं विचरिष्यन्ति शाश्वतम् दैवतैस्तु समागम्य सर्वैश्चेन्द्रपुरोगमैः वृषध्वजस्त्रिपुरः महादेवः प्रसादितः प्रसन्नस्तु महादेवः
देवानेतद्वचोऽब्रवीत् उत्पत्स्यति हितार्थं वः नारी रक्षक्षयावः। एषा देवैः प्रयुक्ता तु क्षुद्यथा दानवान् पुरा भक्षयिष्यति नः सीता राक्षसघ्नीसरावणान्। रावणस्यापनीतेन दुर्विनीतस्य दुर्मतेः अयं निष्ठानको घोरः शोकेन समभिप्लुतः। तं न पश्यामहे लोके यो नः शरणदो भवेत् राघवेणोपसृष्टानां कालेनेव युगक्षये। नास्ति नः शरणं कश्चित् भये महति तिष्ठतां दवाग्निवेष्टितानां हि करेणूनां यथा वने। प्राप्तकालं कृतं तेन पौलस्त्येन महात्मना यत एव भयं दृष्टं तमेव शरणं गतः। इतीव सर्वा रजनीचरस्त्रियः परस्परं सम्परिरभ्य बाहुभिः विषेदुरार्ता भयभारपीडिताः विनेदुरुच्चैश्च तदा सुदारुणम्। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 95तमः सर्गः।